खड्गं चक्रगदेषु चापपरिगाञ्चूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करे श्रीनयनां सर्वाङ्गभूषावृतां नीलस्माद्युतिमासपाददशकां सेवे महाकालिकां यामस्तौष्वपिते हरौ कमलजो हन्तुं मधुं कैटभं हच्छस्त्रकपरशुं गदेषु कुलिशं पद्मं धनुषकुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजिनं शूलं पाशसुदर्शने च ददतीं हस्तैः प्रसन्नानिनां सेवे शैरिभमर्दनीमिह महालक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुशले चक्रं धनुषायकं हस्ताब्जैर्दधतीं घनान्तविलसक्षेतांशतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वती मनुभजे शुम्भादिदयेत्यार्दिनीं श्रीजगदम्बिकायै नमः।